शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। ॐ श्री परमात्मने नमः। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनुं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणम् अस्तुवन्तः कं कर्मचन्तः प्रापुर्यो मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् अस्तुवन्नाम सहस्रेण पुरुषः सत्ततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायस्तुमन्नमश्यंश यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षम् अस्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मो अधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् अस्तवैरचिन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मंगलानां च मंगलं दैवतं देवतानां च भूतानां यो व्यः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगच्छये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णूनां सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ओं विश्वं विष्णु वखट्कारो भूतभव्य भवत्प्रभुः भूतकृद भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थाणु भूतादिनिरव्ययः शम्भो भावनो भर्ता प्रभुः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभो विश्वकर्मा मनुस्त्वष्टा अस्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रीककुब्धाम पवित्रं मंगलम परम ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमो धर्मी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहं संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादि अच्युतः वृखा कपिरमेयात्मा सर्वयोगविनिःश्रितः वसुर्वसुमनाः सत्यः सोमात्मा समितः समः अमोघः पुण्डरीकाक्षो वृःकर्मा वृखाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतस्थाणु वरारोहो महातपाः सर्वगः सर्वविद्भानो विश्वक्सेनो जनार्दनः वेदो वेदविदव्यंगो वेदांगो वेदविद कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यस्तुश्चतुर्दष्टु चतुर्भुजः भ्राजिष्णुभोजनं भुक्ता सहिष्णु जगदादिजः अनुभो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रासुरमोघः सुचिरोर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वैद्यो वैद्यः सदा योगी विरहा माधो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देशवपो श्रीमान् मेयात्मा महादृढिकः महेश्वासो महीवर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः मरीचिदमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सूतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदिग्
दृक्सिंह संधाता संधिमान स्थिरः अजो दुर्मर्षः शास्ता विश्रुतात्मा सुरारिहा गुरुगुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधि अग्रणी ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपातः आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहं संवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधृग् विश्वभिर्विभो सत्कर्ता सत्कृतः साधु जह्नु नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृखाय वृखो विष्णु वृखपर्वा वृखोदरः वर्धमनो वर्धमानश्च विविक्तः श्रुतसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः सीपीविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मंत्रश्चन्द्रासु भास्करद्युतिः अमृतासुभवो भानुः शशुबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभु युगादिकृत द्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्र निदनन्दितः सहस्रजिदनन्दजित इष्टो विशिष्ट शिष्टेष्ट श्रीखंडी नहुको मृगा क्रोधा क्रोधकृत्कर्ता विश्वबाहु महीधरः अच्युतः प्रच्युतः प्राणः प्राणदो वासुवानुजः अपां निधिरधिष्ठान प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दरो यो वरदो वायुवाहनः वासुदेव बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः सुरः सौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभरविन्दाक्ष पद्मगर्भः शरीरभृतः महद्वीरिद्धो वृद्धात्मा महाक्षो गरुणध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरे सर्वलक्षण लक्षण्यो लक्ष्मीवान् शमितिञ्जयः बीछरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान स्थान संस्थान स्थानदो ध्रुवः परद्वे परम अस्पस्तुष्टः पुष्टः सुभिक्षणः रामो विरामो विरजो मार्गो नयो नयो नयः वीरः शक्ति ताम श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुंठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो बदक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणु प्रमाण बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिविष्टो सदाविष्टो अस्थविष्टो भूधर्मयुगो महामखः नक्षत्र नेमि नक्षत्री क्षमः समीहनः यज्ञो महेज्यश्च क्रतुः सत्रं शतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुमृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहरो जितक्रोधो बाहो वीरबाहो विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृतः वत्सरो वत्सलो वत्सिरत्नगर्भो धनेश्वरः धर्मगुप्त धर्मकृद्धर्मे सदसक्षरमक्षरम् अभिज्ञातः सहस्रांशु विधाता कृतलक्षणः गभस्तनेमि सत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूर्दक्षिणः सोमपोमृतपः सोमः पुरोजितपुरुषोत्तमः विनयो जयः सत्यसंधो दासारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुंदो मित विक्रमः अम्भोनिधिरनन्तात्मा महोदधिसयोन्तकः अजो महारः स्वभाव्यो जीता मित्रः प्रमोदनः आनंदो नंदनो नंदः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृंगकृतांतकृत महावराहो गोविंदः सुषेणः कनकांगदे गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधर वेधः स्वांगोजितः कृष्णो दृढ़ संकर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगानंदे वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सशुगतिसत्तमः सुधन्वा खंडपरशुदारुणो द्रविणप्रदः दिविस्तिक सर्वदिव्यासो वाचस्पतिर्योनिजः त्रिसामा सामगः शाम निर्वाणं भेखजं विशक संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणः
शुभांगः शांतिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपति हि श्रीमतांबरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः स्वच्छ स्वंगः शतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेय आत्मा सत्कीर्ति छन्न संशयः उदीर्णः सर्वतश्चूर निशः शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मानर्चितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमि निहावीरः सौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहारी कामदेवः कामपालः कामी कांताकृतागमः अनिर्देश्य वपो विष्णु वीरो अनंतो धनंजयः ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धना ब्रह्मविद ब्राह्मणो ब्रह्मे ब्रह्मणो ब्रह्मज्ञो ब्राह्मण प्रिय महाक्रमो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहवेः अस्तभ्यस्त्वप्रियः स्तोत्रम् स्तुतिः स्तोतारण प्रियः पूर्णः पुरयिता पुण्यः पुण्यकीर्तिर्नामयः मनोवजस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुनाहवेः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्यपरायणः सुरसेनो यदुश्रेष्ठः सनिवासः सूर्यामुनः भूता वासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदोद्रिप्तो दुर्धरोथा पराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सत्मूर्तिः सदाननः एको नैकः सवः कः किं यत् पदमनुत्तमं लोकबन्धुर्लोकनाथो माधो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चंदनांगदे वीरहा विषमः शून्यो धीरता शिरश्चलश्चलः अमानि मान्दो मान्यो लोकस्वामी त्रिलोकधृक सुमेधा मेधजो धन्यः सत्यमेधाधराधर तेजो वृखो द्युतिधरः सर्वशस्त्रं भृतांबरः प्रग्रहो निग्रहो व्यग्रो नैक श्रृंगो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्दस्तु चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकशारंगः सुतंतुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुंदो रत्नाभः सुलोचनः अर्को वाजसनः श्रृंगे जयन्तः सर्वविजये सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महानंदो महागर्तो महाभूतो महानिधि कुमुदः कुंदरः कुंदः पर्जन्यः पावनो नीलः अमृतासो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजी शत्रुतापनः न्यग्रोधोदुम्बरो अश्वत्थश्चाणुरान्ध्रनिषूदनः सहस्राक्षी सप्तजिह्वः सप्तयुधाः सप्तवाहनः अमूर्तिरनुभोचिन्त्यो भयकृद्भयनाशनः अणोबृहत्रिसहस्थूलो गूढ़भृन्निर्गुणो महान् अधृतस्वधृतश्वांस प्राङ्वंशो वंशवर्धनः भारभूत कथितो योगी योगी स सर्वकामधः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दंडो दमयितात्मः अपराजितः सर्वसहो नियंता नियमो यमः सत्त्वां सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियाहोर्ह प्रियकृति प्रीतिवर्धनः विहाय स गतिर्ज्योतिर् सुरुचि भूत विभु रवि विरोचनः सूर्य सविता रविलोचनः अनंतो उद्भोग भोक्ता सुखदो नैकजुग्रजः अनिर्विष्णुसदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्यः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रमविजित शासनः शब्दादिगः शब्दशः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिण क्षमीणाम्बरः विद्वत्तमो वितभया पुण्य श्रवण कीर्तनः उत्तारणो दुष्कृतिहा पुण्यो दुःस्वप्ननाशनः वीरः रक्षण संतो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्त श्रीजितिमन्युभयापः चतुरस्त्रोगभिरात्मा विदिशो व्यादिशो दिशः अनादिर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पसाहसः
प्रजाग्रह ऊर्ध्वर्गः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणलीलः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृद् यज्ञकृद् यज्ञभुग् यज्ञसाधनः यज्ञान्तकृद यज्ञगुह्यमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खभिन्नन्दके चक्रे शाङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः ॐ विष्णवे नमः। ॐ आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। प्रेम से बोलिए लक्ष्मी नारायण भगवान की जय।